श्रीगुरुभ्यो नमः। हरिः ॐ। गणानां त्वा गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमम्। ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनः शृण्वन्नोतिभिः सीदसादनम्। श्रीविघ्नेश्वराय नमः। ॐ प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामभित्र्यवतु। संसरस्वत्यै नमः। सरस्वति नमस्तुभ्यं वरदे कामरूपिणी। विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। ॐ वेदवातस्य वर्तनिमुरोरश्वस्य बृहतः वेदाये अध्यासते। श्रीवेदपुरुषाय नमः। साक्षान्मूलप्रमाणाय विष्णोरमिततेजसे आद्याय सर्ववेदानां ऋग्वेदाय नमो नमः। अथ ऋग्वेदे प्रथमाष्टके प्रथमोऽध्यायः। अग्निमीळे पुरोहितं यजस्य देवमृत्विजम् होतारं रत्नधातमम्। अग्निः पूर्वेभिर्ऋषिभिरेड्यो नूतनैरुता स देवां एह वक्षति। अग्निना रजिमश्नवत्पोषमेव दिवे दिवे यशसं वीरवत्तमम्। अग्नेयं यज्ञमध्वरं विश्वतः परिभूरसि स इद्देवेषु गच्छति। अग्निर्होता कविक्रतुः सत्यश्चित्रश्रवस्तमः देवो देवेभिरागमत्। यदङ्गदाशुषे त्वमग्ने भद्रं करिष्यसि तवेत्तत्सत्यमङ्गिरः। उपत्वाग्ने दिवे दिवे दोषावस्तर्थिया वयम् नमो भरन्त एमसि। राजन्तमध्वराणां गोपामृतस्य दीदिविं वर्धमानं स्वेदमे। स नः पितेव सूनवेऽग्ने सोपायनो भव सजस्वानस्वस्तये। वायवायाहि दर्शते मे सोमा अलङ्कृताः तेषां पाहि श्रुतिहवम्। वायमुक्थेभिर्जरन्ते त्वामच्छाजरिताराः सुतसोमा हर्विदाः। वायो तव प्रपृञ्चतीथेनाजिगातिदाशुषे पुरुची सोमपीतये। इन्द्रवायो इमे सुता उपप्रयोभिरागतम् इन्दवो वामुशन्तिः। वायमिन्द्रश्च चेतथः सुतानां वाजिनीवसु तावायातमुपद्रवत्। वायमिन्द्रश्च सुन्वत आयातमुपनिष्कृतम् मक्ष्वी इत्थाधिया नरा। मित्रं हुवे पूतदक्षं वरुणं च दिशादसम् धियं घृताचीं साधन्त। ऋतेन मित्रावरुणावृता वृथा वृतस्पृशा क्रतुं बृहन्तमाशाथे। कवीनो मित्रावरुणा तु विधाता उरुक्षया दक्षं दधाते अपसम्। अश्विना यज्वरीरिशोऽद्रवत्पाणेषु भस्पति पुरुभुजा च नस्यतम्। अश्विना पुरुदंससा नराशवीरया धिया धिष्ण्यावनतङ्गिराः। तस्रा युवाकवः सुताना सत्या वृक्तबर्हिषः आयातं रुद्रवर्तनी। इन्द्रायाहि चित्रभानो सुता इमे त्वायवाः अन्वेभिस्तनाः पूतासाः। इन्द्रायाहि धियेषितो विप्रजूतः सुतावतः उपब्रह्माणि वाघताः। इन्द्रायाहितो तु जान उपब्रह्माणि हरिवः सुते दधिष्वनश्चनाः। ओमासश्चर्षणीधृतो विश्वे देवास आगत दाश्वांशो दाशुषः सुतम्। विश्वे देवासो अप्तुरः सुतमागन्ततूर्णयः उस्रा इव स्वसराणि। विश्वे देवासो अस्रिध एहि मायासो अद्रुहाः मेधञ्जुषन्त वह्नयः। पावकानः सरस्वती वाजेभिर्वाजिनीवती यज्ञम् वष्टु धिया वसुः। चोदयित्री सूनृतानाम् चेतन्ती सुमतीनाम् यज्ञम् दधे सरस्वती। महो अर्णः सरस्वती प्रचेतयति केतुना धियो विश्वा विराजति। स्वरूपकृत्ममूतये सुदुघामिव गोदुहे सोमसिद्यविद्यवि उपनः सवनागहि सोमस्य सोमपाः पिब गोदा इद्रेवतो मदाः। अथा ते अन्तमानाम् विद्यामसुमतीनाम् मानो अतिख्य आगहि। परेहि विग्रमस्तृतमिन्द्रम् पृच्छामि पश्चितम् यस्ते सखिभ्य आवरम्। उत ब्रुवन्तु नो निदो निरन्यतश्चिदारत दधाना इन्द्र इद्दुवाः। उत नः सुभगाङ्गरिर्वोचेयुर्दस्म कृष्टयाः स्यामेदिन्द्रस्य शर्मणि। हेमाशु माशवे भरयज्ञश्रियम् नृमादनम् पतयन्मन्दयत्सखम्। अस्य पीत्वा शतक्रतो घनो वृत्राणामभवः प्रावो वाजेषु वाजिनम्। तन्त्वा वाजेषु वाजिनम् वाजयामः शतक्रतो धनानामिन्द्रसातये। यो रायो वनिर्महान् सुपारः सुन्वतः सखा तस्मा इन्द्राय गायत। आद्वेदानिषीदतेन्द्रमभिप्रगायत सखाय स्तोमवाहसः। पुरोतमम् पुरूणामीशानम् वार्याणाम् इन्द्रम् सोमे सचा सुते। सखा नो योग आपुवत्सराये स पुरन्ध्याम् गमद्वाजेभिरासनाः। यस्य संस्थेन वृण्वते हरिः समत्सु शत्रवः तस्मा इन्द्राय गायत। सुतपाव्ने सुताहेषु च योयन्ति वीतये सोमासो दध्याशिरः। त्वम् सुतस्य पीतये सद्यो वृद्धो अजायथाः इन्द्रज्यैष्ठ्याय सुक्रतो। आत्वा विशन्ताशवः सोमास इन्द्रगिर्वणः शन्ते सन्तु प्रचेतसे। त्वाम् स्तोमा अभिवृधन् त्वामुक्था शतक्रतो त्वाम् वर्धन्तु नो गिराः। अक्षितोतिः सनेदिमम् वाजमिन्द्रः सहस्रिणम् यस्मिन् विश्वानि पौंस्या। मानो मर्ता अभिद्रुहन्तनूनामिन्द्रगिर्वणः ईशानो यवयावधम् युञ्जन्ति ब्रध्नमरुषम् चरन्तम् परितस्थुषाः। रोचन्ते रोचना दिवि युञ्जन्त्यस्य काम्या हरे विपक्षसारथे। शोणा धृष्णो नृवाहसा केतुम् गृण्वन्न केतवे पेशो मर्या अपेशसे। समुषद्भिरजायथाः आदः स्वधामनु पुनर्गर्भत्वमेरिरे तथा नानामयज्ञियम्। वीळुचिदारुजत्नुभिर्गुहाचिदिन्द्रवह्निभिः अविन्द उस्रिया अनु देवयन्तो यथा मतिमच्छा विदद्वसुङ्गिराः। महामनोषतश्रुतम् इन्द्रेण संविदृक्षसे सञ्जग्मानो अभिभ्युषा मन्दो समानवर्चसा। अनवद्यैरभिद्युभिर्मखः सहस्वदर्चति गणैरिन्द्रस्य काम्यैः। अतः परिज्मन्नागहि दिवो वा रोचनादधि समस्मिन् वृञ्जते गिराः। इतो वा सातिमीमहे दिवो वा पार्थिवादधि इन्द्रम् महो वा रजसः। इन्द्रमिद्गाथिनो बृहदिन्द्रमर्केभिरर्किणाः इन्द्रम् वाणीरनूषत। इन्द्र इद्धर्योः सदा सम्मिश्लावचोयुजा इन्द्रो वज्रेहिरण्ययाः। इन्द्रो दीर्घाय चक्षसः सूर्यम् रोहयद्दिवि विगोभिरद्रिमैरयत्। इन्द्रवाजेषु नो वसहस्रप्रधनेषु च उग्र उग्राभिरूतिभिः। इन्द्रम् वयम् महाधन इन्द्रमर्भे हवामहे युजम् वृत्रेषु वज्रिणम्। स नो वृषन्दमुञ्चरुम् सत्रादावन्नपावृधि अस्मभ्यमप्रतिष्कुतः। तुञ्जे तुञ्जेय उत्तरे स्तोमा इन्द्रस्य वज्रिणाः न विन्धे अस्य सुष्टुतिम्। वृषा यूथे वंसगः कृष्टीर्यर्त्योजसा ईशानो अप्रतिष्कुतः। य एकश्चर्षणीनाम् वसूनामिरज्यते इन्द्रः पञ्चक्षितीनाम्। इन्द्रम् वो विश्वतस्परिहवामहे जनेभ्यः अस्माकमस्तु केवलः। एन्द्रसानसिं रयिं सजित्वानं सदासहम् वर्षिष्ठमूतये भर। नियेन मुष्टिहत्ययानि वृत्रारुणधामहै त्वोता सोऽन्यर्वता। इन्द्रत्वोता स आवयम् वज्रम् घनादधीमहि जयेम संयुधि स्पृधाः। वयम् शूरेभिरस्त्रभिरिन्द्रत्वया युजा वयम् सासह्यामवृतन्यतः। महाम् इन्द्रः परश्चनुमहित्वमस्तु वज्रिणे द्यौर्न प्रथिनाशवाः। समोहे वाय आशतनरस्तोकस्य सनितौ विप्रासो बाधियायवाः। यः कुक्षिः सोमपातमः समुद्र इव पिन्वते उर्वीरापो न काकुदाः। एवाह्यस्य सूनृता विरप्षी गोमती मही पक्वा शाखा न दाशुषे। एवाहि ते विभूतय ऊतय इन्द्रमावते सद्यश्चित्सन्ति दाशुषे। एवाह्यस्य काम्यास्तोम उक्थम् च शंस्या इन्द्राय सोमपीतये। इन्द्रे हि मत्स्यन्धसो विश्वेभिः सोमपर्वभिः महाम् अभिष्टिरोजसा। एमेनं सृजता सुते मन्दिमिन्द्राय मन्दिने चक्रिम् विश्वानि चक्रये। मत्स्वा सुषिप्रमन्दिभिः स्तोमेभिर्विश्वचर्षणे स चैषु सवनेष्वा। असृग्रमिन्द्रते गिरः प्रतित्वामुदहासत अजोषा वृषभम् पतिम्। सञ्चोदय चित्रमर्वाग्राध इन्द्रवरेण्यम् असदित्ते विभु प्रभो। अस्मान्सु तत्र चोदयेन्द्रराजेरभस्वतः त्वमिद्युम् न यशस्वतः। सङ्गोमदिन्द्रवाजमदस्मे पृथुश्रवो बृहत् विश्वायुर्धेह्यक्षितम्। अस्मे धेहि श्रवो बृहद्युम्नम् सहस्रसातमम्। इन्द्रतारथिनीरिषाः वसोरिन्द्रम् वसुपतिम् गीर्भिर्गृणन्त ऋग्मियम्। होमगन्तारमूतये सुते सुतेऽन्योकसे बृहद्बृहत एतरिः इन्द्राय शूषमर्चति। गायन्ति त्वा गायत्रिणोर्चन्त्यर्कमर्किणाः ब्रह्माणस्त्वा शतक्रतमुद्वंशमिव येमिरे। यत्सानोः सानुमारुहद्भूर्यस्पष्टकर्त्वम् तदिन्द्रो अर्थम् चेतति यूथेन वृष्णिरेजति। युक्ष्वा हि केशिना हरिवृषणा वक्ष्यप्रा अथा न इन्द्रसोमपा गिरामुपश्रुतिम् चरा। एहि स्तोमाम् अभिस्वराभिगृणीह्यारुवा ब्रह्म च नो वसो सचेन्द्रयज्ञम् च वर्धय। उक्थमिन्द्राय शंस्यम् वर्धनम् पुरुनिश्रिते शक्रो यथा सुतेषु नो रारणत्सख्येषु च। तमित्सखित्व एमहेतम् रायेतम् सुवीर्ये स शक्र उत नः शकदिन्द्रो वसुदयमानः। सुविव्रतम् सुनिरजमिन्द्रत्वादातमिद्यशाः गवामपौ रजम् हृदि कृणुष्वराधो अद्रिवः न हि त्वा रोदसे उभे ऋखायमाणमिन्वतः येषस्वर्वतेरपः सङ्गा अस्मभ्यम् धूनुहि आश्रुत्कर्णश्रुतेहवन्नो चिद्दधिष्व मे गिराः इन्द्रस्तोममिमम् मम कृष्वायुजश्चिदन्तरम् विद्माहि त्वा वृषन्तमम् वाजेषु हवनश्रुतम् वृषन्तमस्य होमः ऊतिम् सहस्रसातमाम् आदो न इन्द्रकौशिकमन्दसानः सुतम् पिब नव्यमायुः प्रसूतिरकृधे सहस्रसामृषिम् परित्वा गिर्वणो गिर इमा भवन्तु विश्वताः वृद्धायुमनुवृद्धयो जुष्टा भवन्तु जुष्टयः इन्द्रम् विश्वाः अभिवृधन् समुद्रव्यच सङ्गिराः रथेतमम् रथीनाम् वाजानाम् सत्पतिम् पतिम् सख्येत इन्द्रवाजिनो माभेमशवसस्पते त्वामभिप्रणोऽनुमोजेतारमपराजितम् पूर्वेरिन्द्रस्य रातयो न विदस्यन्त्यूतयाः यदेवाजस्य गोमतस्तोत्रभ्यो मंहते मखम् पुराम् भिन्दुर्युवा कविरमितौजा अजायत इन्द्रो विश्वस्य कर्मणो धर्ता वज्रे पुरुष्टुतः त्वम् वरस्य गोमतोपावरद्रिवोबिलम् त्वाम् देवा अभिभ्युषस्तुज्यमानास आविषुः तवाहं शूररातिभिः प्रत्यायम् सिन्धुमावदन् उपातिष्ठन्त गिर्वणो विदुष्टे तस्य कारवाः मायाभिरिन्द्रमायिनम् त्वम् शुष्णमवातिरः विदुष्टे तस्य मेधिरास्तेषाम् श्रवांस्युत्तिर इन्द्रमीशानवोजसाभिस्तोमाः अनूषत सहस्रय्यस्य रातय उत वासन्ति भूयसीः अग्निन्दूतम् वृणीमहे होतारम् विश्ववेदसम् अस्य यज्ञस्य सुक्रतुम् अग्निमग्निम् हवेमभिः सदा हवन्त विश्पतिम् अव्यवाहम् पुरुप्रियम् अग्ने देवाम् इहावह जज्ञानो वृत्तबर्हिषे असि होता न ईड्याः ताङ्कुशतो विबोधय यदग्ने यासि दूत्यम् देवैरासत्सि बर्हिषे घृताहवनदीदिवः प्रतिष्मरिषतोदः अग्ने त्वम् रक्षस्विनाः अग्निनाग्निः समिध्यते कविर्गृहपतिर्युवा अव्यवार्जुह्वास्यः कविमग्निमुपस्तुहि सत्यधर्माणमध्वरे देवममीव चातनम् यस्त्वामग्ने हविष्पतिर्दूतम् देव सपर्यते तस्य स्म प्राविता भव यो अग्निम् देववीतये हविष्माङ्गाविवासति तस्मै पावकमृळय स नः पावकदीदिवोऽग्ने देवाम् इहावह उपयज्ञम् हविश्च नः स नस्तवान आभरगायत्रेण नवीयसा रजिम् वीरवतीमिषम् अग्नेः शुक्रेण शोचिषा विश्वाभिर्देवहूतिभिः इमम् स्तोमम् जुषस्वनः सुसमिद्धो न आवह देवाङ्गग्ने हविष्मते होतः पावकयक्षि च मधुमन्तम् तनो नपाद्यज्ञम् देवेषु नः कवे अद्याकृणुहि वीतये न राशंसमिह प्रियमस्मिन् यज्ञ उपह्वये मधुजिह्वम् हविष्कृतम् अग्नेः सुखतमे रथे देवाम् ईडित आवह असि होतामनुर्हितः स्तृणीतबर्हिरानुषघृतपृष्ठम् मनीषिणः यत्रामृतस्य चक्षणम् विश्रयन्तामृतावृधो द्वारो देवीरसश्चताः अद्यानूनम् च यष्टवे नक्तोषासाः सुपेशसास्मिन् यज्ञ उपह्वये इदम् नो बर्हिरासदे तासु जिह्वा उपह्वये होतारा दैव्याः कवी यज्ञन्नो यक्षतामिमम् इळा सरस्वती मही तिस्रो देवीर्मयो भुवाः बर्हिस्येदन्त्वस्रिधाः। इह त्वष्टारमग्रियम् विश्वरूपमुपह्वये। अस्माकमस्तु केवलः। अवसृजा वनस्पते देवदेवेभ्यो हविः प्रदातुरस्तु चेतनम्। स्वाहा यज्ञम् कृणोतनेन्द्राय यज्वनो गृहे तत्र देवामुपह्वये। ऐभिरग्ने दुवो गिरो विश्वेभिः सोमपीतये देवेभिर्याहि यक्षि च। आत्वा कण्वा अहोषत गृणन्ति विप्रते धियाः देवेभिरग्न आगहि। इन्द्रवायो बृहस्पतिम् मित्राग्निम् भूषणम् भगम् आदित्यान् मारुतम् गणम् प्रवो भ्रियन्त इन्दवो मत्सरामादयिष्णवाः द्रप्सा मध्वश्च मोषदाः। ईडते त्वामवस्य वः कण्वासो वृत्तबर्हिषः हविष्मन्तो अलङ्कृताः। घृतपृष्ठा मनोयुजो ये त्वा वहन्ति वह्नयः आदेवान् सोमपीतये। तान् यजत्राङ्कृतावृतोऽग्ने पत्नीवतस्कृधि मध्वः सुजिह्ववाजय। ये यजत्राय ईड्यास्ते ते पिबन्तु जिह्वया। मधोरग्ने वषट्कृति आकीं सूर्यस्य रोचनाद्विश्वान् देवाङ्कुशर्बुधाः विप्रोहो ते हवक्षति। विश्वेभिः सोम्यम् मध्वग्न इन्द्रेण वायुना विवाहमित्रस्य धामभिः तम् होतामनुर्हितोऽग्ने यज्ञेषु सीदसि। सेमन्नो अध्वरं यज युक्ष्वाह्यरुषीरथे हरितो देवरोहिताः ताभिर्देवाङ्गिहावः। इन्द्रसोमम् पिब ऋतुना त्वा विशन्तिन्दवः मत्सरासस्तदोकसः। मरुतः पिबत ऋतुना पोत्राद्यज्ञम् पुनीतना योऽयम् हिष्ठासु दानवः। अभियज्ञम् गृणीहि नोऽग्नावोनेष्टः पिब ऋतुना त्वम् हि रत्नधा असि। अग्ने देवाङ्गिहावः सादया योनिषु त्रिषु परिभूष पिब ऋतुना ब्राह्मणादिन्द्रराधसः पिबा सोममृतोऽम्रनो तवेद्धि सख्यमस्त्रतम्। युवम् दक्षम् धृतौरतमित्रा वरुणदूढम् ऋतुना यज्ञमाशाथे। द्रविणोदाद्रविणसोऽग्रावहस्तासो अध्वरे यज्ञेषु देवमीडते। द्रविणोदाददातु नो वसूनि शृण्विरे देवेषु तावनामहे। द्रविणोदाः पिपीषति जुहोत प्रचतिष्ठत नेष्ट्रादृतुभिरिष्यत। यद्वा तुरीयमृतुभिर्द्रविणोदो यजामहे अधस्मानो दतिर्भव। अश्विना पिबतं मधुरेत्यग्ने शुचिव्रता ऋतुना यज्ञवाहसा। गार्हपत्येन सन्त्य ऋतुना यज्ञनीरसि देवान् देवयते यज। आत्वा आवहन्तु हरयो वृषणं सोमपीतये इन्द्रत्वा सूरचक्षसः। इमा धानाकृतस्नुवो हरे इहोपवक्षतः। इन्द्रं सुखतमे रथे इन्द्रं प्रातर्हवामह इन्द्रं प्रयत्यध्वरे इन्द्रं सोमस्य पीतये। उपनः सुतमागहि हरिभिरिन्द्रकेशिभिः सुते हित्वा हवामहे। सेमन्नः स्तोममागह्युपेदं सवनं सुतम् कौरो न तृषितः पिब। इमे सोमास इन्दवः सुतासो अधिबर्हिषि ताङ्गिन्द्रसहसे पिब। अयन्ते स्तोमो अग्र्यो हृदि स्पृगस्तु शन्तमः। अथा सोमं सुतं पिब। विश्वमित्सवनं सुतमिन्द्रो मदाय गच्छति वृत्रः सोमपीतये। सेमन्नः काममावृणगोभिरश्वैः शतक्रतो स्तवामत्वा स्वाध्याः। इन्द्रावरुणयोरहं सम्राजोरव आवृणे तानो मृळात ईदृशे। गन्ताराहिष्ठो वसे हवं विप्रस्य मावतः धर्ताराजर्षणीनाम् अनुकामम् तर्पयेथामिन्द्रावरुणराय आ। तावान्नेदिष्ठमीमहे। युवाकु हि शचीनां युवाकु सुमतीनां भूयाम वाजदाम्नाम् इन्द्रः सहस्रदाम्नां वरुणः शंस्यानां क्रतुर्भवत्युक्थ्याः। तयोरिदवसा वयं सनेम निच धीमहि स्यादुत प्ररेचनम्। इन्द्रावरुणवामहं भुवे चित्राय राधसे अस्मान् सुजिज्ञुषस्कृतम्। इन्द्रावरुणनो नु वां सिषासन्तेषु धीष्वा अस्मभ्यं शर्म यच्छतम्। प्रवामश्नोतु सुष्टुतिरिन्द्रावरुणयां भुवे यामृथाथे सधस्तुतिम्। सोमानं स्वरणं कृणुहि ब्रह्मणस्पते कक्षेवन्तय्य औषिजः। यो रेवान्यो अमीवहावसुवित्पुष्टिवर्धनः स नः सिषक्तु यस्तुरः। मानः शंसो अररुषो धूर्तिः प्रणङ्मर्त्यस्य रक्षाणो ब्रह्मणस्पते। सखा वीरो नरिष्यति यमिन्द्रो ब्रह्मणस्पतिः सोमो हिनोति मर्त्यम्। त्वन्तं ब्रह्मणस्पते सोम इन्द्रश्च मर्त्यम् दक्षिणापात्त्वं हसः सदसस्पतिमद्भुतं प्रियमिन्द्रस्य काम्यम्। सनिं मेधामयाशिषम् यस्मादृतेन सिद्ध्यति यज्ञो विपश्चितश्चन स धीनां योगमिन्वति। आदृध्नोति हविष्कृतिं प्राञ्चं कृणोत्यध्वरम् होत्रा देवेषु गच्छति। न राशंसं सुदृष्टममपश्यं सप्रथस्तमम् दिवो न सद्ममखसं प्रतित्यञ्चारुमध्वरङ्गोपीठाय प्रहूयसे। मरुद्भिरग्न आगहि नहि देवो न मर्त्यो महस्तव क्रतुं परः। मरुद्भिरग्न आगहि ये महोरजसो विदुर्विश्वे देवासो अद्रुहाः। मरुद्भिरग्न आगहि य उग्रा अर्कमानृजुरनाधृष्टा स ओजसा। मरुद्भिरग्न आगहि ये शुभ्रा घोरवर्पसः सुक्षत्रासो रिशादसः। मरुद्भिरग्न आगहि ये नाकस्याधिरोचने दिवि देवास आसते। मरुद्भिरग्न आगहि य ईङ्खयन्ति पर्वतान् तिरः समुद्रमर्णवम्। मरुद्भिरग्न आगहि आये तन्वन्ति रश्मिभिस्तिरः समुद्रमोजसा। मरुद्भिरग्न आगहि अभित्वा पूर्वपीतये सृजामि सोम्यं मधु। मरुद्भिरग्न आगहि। इति प्रथमाष्टके प्रथमोऽध्यायः।